್ಯೋ ನಮಃ ಓಂ ಎಲ್ಲರಿಗೂ ನನ್ನ ನಮಸ್ಕಾರಗಳು ನಾನು ಅಗ್ರೇಸರ ಎಸ್ ಭಾರದ್ವಾಜ್ ನಾನು ಶ್ರೀ ಕೇಶವ ಕೃಪಾ ವೇದ ಯೋಗ ಕಲಾ ಶಿಬಿರದಲ್ಲಿ ಓದಿರುತ್ತೇನೆ ನಾನು ಇಂದು ಗಣೇಶ ಸೂಕ್ತವನ್ನು ಹೇಳುತ್ತೇನೆ ಓಂ ಆ ಇಂದ್ರ ಚಿತ್ರಂ ಚಿತ್ರ सन्द्रभाया महाहस्ते दक्षिणेना विद्माहित्वा त्वा आत्तु विदेष्णं तुविदेष्णं तु विमाघं तु विमात्रमवोभिः नहि आशूरदेवानमर्ता आसुरित्सं भीमन्नघा मारयन्ते एतोन् इन्द्रं स्तवामेश न सामर्दिशन्नः प्रस्तोषदुपागाशिशत्रवत्साम गीयमा आनम् अभिराधा सा जुगुरत् आ दक्षीणेनाभिसव्येन प्रमृषा इन्द्र मानो वसोर्निर्भाक उपक्रमस्त्वा भारधृशता दृष्णो जनाना अदा आशोष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रे त्वः अस्माभिः सुदं सानुहि सद्यो जुगस्ते अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षो जारन्ते गणानान्त्वा गणपातिं हवामहे कविं श्रृण्वनोति विस्तीदसदानम् निषुषि ईदगणपते गणेशु त्वामाहुर्वि प्राथमं कवीनां नरुते त्वत्क्रियते किञ्च नारे महामर्थं माघवञ्चित्रमर्चा अभिज्ञानो सखे बोधिवासुपते बोधि वासुपते सखी ईनां ऋणं कृत्सत्यशुष्मा भक्ते चिदाभाज राये अस्मान् ॐ शान्ति